सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द. दशकम् 26. इन्द्रद्युम्न पाण्ड्यकण्ठादिराजस् त्वद्भक्तात्मा चन्दनाक्रौ कदाचित् त्वत्सेवायां मग्नधीरालुलोके नैवाकस्त्वं प्राप्तमाधिक्यकामं कुम्भोद्भूतिः संवृतक्रोधभारः स्तब्धात्मा त्वं हस्तिभूयं भजेति सद्वादैनं प्रत्यगात् सोऽभिलेभे हस्तीन्द्रत्वं त्वत्स्मृतिव्यक्तिधन्यं दुक्ताम्बोते मध्यभाजित्रिकूडे क्रीडन् शैले यूतभोऽयं वसाभिः सर्वान् जन्तूनत्यवर्तिष्ठशक्त्या त्वद्भक्तानां कुत्र नोत्कर्षलाभः स्वेन स्तेम्ना दिव्यते सत्त्वशक्त्या सोऽयं केतान् अप्रजानन् कदाचित् शैलप्रान्ते घर्मतान्तःसरस्यां यूदैः सार्धं त्वत्प्रनुन्नोऽभिरेमे हुहुस्तावत् देवलस्यापि शापात् ग्राहीभूतस्तज्जले वर्तमानः जग्राहैनं हस्तिनं पाददेशे शान्त्यर्थं हि श्रान्तितोषिस्वगानां त्वत्सेवाया वैभवादुर्निरोधं युत्यन्तं तं वत्सराणां सहस्रं प्राप्ते काले त्वत्पदैकाक्र्यसिद्ध्यै नक्राक्रन्दं हस्तिवर्यं व्यदास्त्वम् आदिव्यक्तप्राक्तनज्ञानभक्तिः शुण्डोक्षिप्तैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्तं निर्विशेषात्मनिष्ठं स्तोत्रश्रेष्ठं सोऽन्वगातीत्परात्मन् श्रुत्वा स्तोत्रं निर्गुणस्त्वं समस्तं ब्रह्मेशान्यै नाहमित्यप्रयादे सर्वात्मा त्वं भूरिकारुण्यवेगात् ताक्ष्यारूढप्रेक्षितो भूपुरस्तात् हस्तीन्द्रं तं हस्तभक्मेन धृत्वा चक्रेण त्वं नक्रवर्यं व्यदारिः गन्धर्वेष्मिन्मुक्तशापे सहस्ति त्वत्सारूप्यं प्राप्यते दीप्यते स्म. श्रीहरये नमः. श्रीहरये नमः. श्रीहरये नमः. गोपिका जीवनस्मरणं गोविन्दा गोविन्दा. ஜெய் போலோ கஜேந்திர வரதனுக்கு ஜெய். ஏதத்விருத்யம் த்வாம் சமாம்ச பிரகேயோ ஏதத்விருத்தம் த்வாம் சமாம்ச பிரகேயோ காயேத் சோயம் பூயசே ஸ்ரேயசே ஸ்யாத் இத்யுக்த்வைனம் தேன சார்தம் கதஸ்த்வம் திஷ்ண்யம் விஷ்ணோ பாஹி வாதாலயேஷ. ஹரி ஓம்.